अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणगन्त्वस्मे प्रजापते चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् विन्देयम् गामश्वम् पुरुषानहम् अश्वपूर्वामृतमद्याम् हस्तिनादप्रबोधिनी श्रियम् देवीमुपह्वये श्रीर्महादेवेऽर्चुषताम् ताम् सोऽस्मिताम् हिरण्यप्राकारा मात्राम् ज्वलन्तीम् वृत्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवतुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीमे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाल्या अलक्ष्मीः उपैतु माम् देव सकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे शुक्तिपासामलाम् ज्येष्ठामलक्ष्मीम् नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान्निर्मृदमे गृहात् गन्धद्वारा दुरादर्शा नित्यपुष्टाम् करिष्यामि ईश्वरीकुम् सर्वभूतानाम् तामिहोपह्वये श्रियम् मनसता महाभूतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य मयि श्रीशयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् भासय मे कुले मातरम् पद्ममालिनी आपसृजन्तु स्निग्धानि चित्री तपस मे गृहे निज देवी मातरम् श्रियम् भासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनी चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह आद्राम् व्यक्करिणीम् यष्टिम् सुवर्णाम् हेममालिनी सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह ताम् महावह जातवेदो लक्ष्मीमनपगामिनीः यस्याम् हिरण्यम् प्रभूतम् गावो दास्यो स्वाहान् विन्देयम् पुरुषानहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्रयम्बके देवि नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते ॐ महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् हरति तत्
ఆహార్యేభ్యనో ఆహార్యత్నమిత్యన్వాహార్య సార్ కోయి సరింగ్ సార్ అందరు సార్ అందరు Yeah.
द्वादशं जहोति जहोति द्वादशं द्वादशं जहोति द्वादश द्वादश जहोति द्वादशं द्वादशं जहोति द्वादश जहोति द्वादश द्वादश जहोति जहोति द्वादश मासा मासात् द्वादश जहोति जहोति द्वादश मासाः द्वादश मासा मासात् द्वादश द्वादश मासाः संवत्सर संवत्सरो मासात् द्वादश द्वादश मासाः संवत्सरः मासा संवत्सर संवत्सरो मासा मासा संवत्सर संवत्सरे संवत्सरे संवत्सरो मासा मासा संवत्सर संवत्सरे संवत्सर संवत्सरे संवत्सरे संवत्सर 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 एवैव संवत्सरे संवत्सर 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 एव संवत्सरमिति संवत्सरः संवत्सर एवैव संवत्सरे संवत्सर एव प्रति प्रत्येव संवत्सरे संवत्सर एव प्रति संवत्सरदिति संवत्सरे एव प्रति प्रत्येवैव प्रतिष्ठति तिष्ठति प्रत्येवैव प्रतिष्ठति प्रतिष्ठति तिष्ठति प्रति प्रतिष्ठति तिष्ठतीति तिष्ठति वह्निनैव वह्नि यज्ञस्यावरुन्धे मिथुनौ गावौ ददाति मिथुनस्यावरुध्यै वासौ ददाति सर्वदेवत्यं वैवासः सर्वा एव देवताः प्रीणाति आद्वादशभ्यो ददाति द्वादश मासाः संवत्सरः संवत्सर एव प्रतिष्ठति काममूर्ध्वं नेयम् आरिमितस्य यजमानस्य यजमानस्य प्राणः प्राणो यजमानस्य पशुना पशुना यजमानस्य प्राणः प्राणो यजमानस्य पशुना प्राण इति प्राणः यजमानस्य पशुना पशुना यजमानस्य यजमानस्य पशुना यज्ञो यज्ञः पशुना यजमानस्य यजमानस्य पशुना यज्ञः पशुना यज्ञो यज्ञः पशुना पशुना यज्ञो देवेभिर्देवेभिर्यज्ञः पशुना पशुना यज्ञो देवेभिः यज्ञो देवेभिर्देवेभिर्यज्ञो यज्ञो देवेभिः सह देवेभिर्यज्ञो यज्ञो देवेभिः सह देवेभिः सह सह देवेभिर्देवेभिः सह देवजानो देवजानः सह देवेभिर्देवेभिः सह देवजानः सह देवजानो देवजानः सह सह देवजानः देवजानमिति देवयानः जीवन् देवानां देवानां जीवन् जीवन् देवानामप्यपि देवानां जीवन् जीवन् देवानामपि देवानामप्यपि देवानां देवानामप्ये त्वे त्वपि देवानां देवानामप्येरु अप्ये त्वेत्वप्यप्येदुपाथः पाथ एत्वप्यप्येदुपाथः एदुपाथः पाथ एत्वेदुपाथः सत्याः सत्याः पाथ एत्वेदुपाथः सत्याः पाथ सत्या सत्या पाथ पाथ सत्या संत संत सत्या पाथ पाथ सत्या संत सत्या संत संत सत्या सत्या संत यजमानस्य यजमानस्य संत सत्या सत्या संत यजमानस्य संत यजमानस्य यजमानस्य संत संत यजमानस्य कामाः कामाः यजमानस्य संत संत यजमानस्य कामाः यजमानस्य कामाः कामा यजमानस्य यजमानस्य कामाः कामाः इति कामाः पशुभ्योऽधीन्द्रम् तदिन्द्रञ्यशाक्षत् तदेनन्नादिप्राच्यवत इन्द्रिव यशस्वी भवति ॐ ृणाभाय सत्यासन्दयजमानस्य कामाः प्राणायजमानस्य पशुना यज्ञो देवेभिः सह देवजानः जीवन् देवानामप्येकपाथः सत्यासन्तु यजमानस्य कामाः वशनी वशासि सशद्यत्रामनसागर्भाशयत् वशा त्वं वशनी रक्ष देवान् सत्यासन्दयजमानस्य कामाः
பாலேஷ்வர் கத்து